चित्सभानायकम् वन्दे चिन्ताधिकफलप्रदम् अपर्णास्वर्णकुम्भाधकुचाश्लिष्टकळेबरम् विराट्हृदयपद्मस्य त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु शिवकामीकुचाम्भोज सव्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु करस्थडमरुद्धानपरिष्कृतरवादमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु नारदब्रह्मगोविन्द वीणातालमृदङ्गकैः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु जैमिनीम् व्याघ्रपाच्छेष स्तुतिस्मेरमुखम्बुजः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु तिल्वविप्रैस्त्रयीमार्गपूजिताङ्घ्रिसरोरुहः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु मन्त्रनूपुरपद्मझणझणिरदिङ्मुखः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु अष्टलक्ष्मीप्रदातारम् शिष्टपालनतत्परम् इष्टार्थदायिनम् वन्दे ह्यष्टमूर्तिस्वरूपिणम् ओ शुक्लाम्बरधरम् विष्णुम् शशिवर्णम् चतुर्भुजम् प्रसन्नवदनम् ध्यायेत् सर्वविघ्नोपशान्तये गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परम् ब्रह्म तस्मै श्रीगुरवे नमः यस्मात् सर्वम् समुत्पन्नम् चराचरमिदम् जगति इदम् नमो नटेशाय तस्मै कारुण्यमूर्तये ॐ कैलासशिखरे रम्ये रत्नसिंहासने स्थितम् शङ्करम् करुणामूर्तिम् प्रथितम् शङ्करम् करुणामूर्तिम् प्रणम्य परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तः श्रुतम् महादेव परयामुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी भगवन् भव सर्वज्ञ भवतापहराम्यया त्वत्तः श्रुतम् महादेव सर्वम् नाम सहस्रकम् नटेशस्य तु नामानि न श्रुतानि मया प्रभो असकृत्प्रार्थितोऽपि तन्न तत्कथितवानसि इदानीम् कृपया शम्भो वदवाञ्छाभिपूर्तये श्रीशिवः साधु साधु महादेवी पृष्ठम् सर्वजगद्धितम् पुरानारायण श्रीमान् लोकरक्षापरायणः क्षीराब्धौ सुचिरम् कालम् साम्बमूर्तिधरम् शिवम् मामेकाग्रेण चित्तेन ध्यायन्यवसदच्युतः तपसा तस्य सन्तुष्टः प्रसन्नोऽहम् कृपावशात् ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या माम् पर्यपूजयति तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरम् वरजहे वत्स यदिष्टम् मनसि स्थितम् तत्ते दास्यामि न चिरादित्युक्तः कमलेक्षणः प्राह माम् परया भक्त्या वरम् दास्यसि चेत्प्रभो रक्षार्थम् सर्वजगतामसुराणाम् क्षजाय च सार्वात्मयोगसिद्ध्यर्थम् मन्त्रमेकम् ममादिश इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके सञ्चिन्त्यानुत्तमम् स्तोत्रम् सर्वेषाम् सर्वसिद्धितम् नटेशनाम साहस्रमुक्तवानस्मि विष्णवे तेन जित्वा सुरान् सर्वान् रक्ष सकलम् जगति सार्वात्म्ययोगसिद्धिम् च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके
पठनान्मननाद्यस्य नृत्यम् दर्शयति प्रभुः सर्वपापहरम् पुण्यम् सर्वरक्षाकरम् नृणाम् सर्वैश्वर्यप्रदम् सर्वसिद्धिदम् मुक्तिदम् परम् वक्ष्यामि शृणु हे देवी नाम साहस्रमुत्तमम् ओम् अस्य श्रीनटेशसाहस्रनाम महामालामन्त्रस्य सदाशिवऋषिः महाविराट्छन्दः श्रीमन्नटेश्वरो देवता ॐ श्रीशिवाय नमः इति बीजम् ॐ अनन्तशक्तये नमः इति शक्तिः ॐ श्रीमहेश्वराय नमः इति कीलकम् श्रीनटेश्वरप्रसादसिद्ध्यर्थे जपे विनियोगः ॐ नम्याय नमः अङ्गुष्ठाभ्याम् नमः ॐ स्वाहा नमः तर्जनीभ्याम् स्वाहा ॐ वषट्काराय नमः मध्यमाभ्याम् वषटे ॐ हुङ्काराय नमः अनामिकाभ्याम् हुम् ॐ वौषट्काराय नमः कनिष्ठिकाभ्याम् वौषटे ॐ फट्कराय नमः करतलकरपृष्ठाभ्याम् फटे ॐ नम्याय नमः हृदयाय नमः ॐ स्वाहा नमः शिरसे स्वाहा ॐ वषट्काराय नमः शिखायै वषटे ॐ हुङ्काराय नमः कवचाय हुम् ॐ वौषट्काराय नमः नेत्रत्रयाय वौषटे ॐ फट्कराय नमः